इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादः। आदौ मुख्यवार्ताः। महाराष्ट्र झारखण्डयोः सम्भावित विधानसभा निर्वाचनयोः प्रसंगे राजनीतिकदलैः प्रचाराभियानानि तीव्रतया विधीयन्ते। प्रधानमन्त्री भाजपेति दलस्य च वरिष्ठनेता श्री नरेन्द्र मोदी धूले नाशिकयोः नैर्वाचनिकसभे सम्बोधितवान्। राष्ट्रपतिपदासीनया द्रौपदी मुर्मुवर्यया उक्तं यत् भ्रष्टाचारः एकः रोगः अस्ति, अयञ्च समूलतया नाशयितव्यः। विदेशमन्त्री डॉक्टर जयशंकरः भारत आसियानयोर्मध्ये सहयोगात्मकरणनीतेः महत्त्वं प्रतिपादयन् सबलम् उक्तवान् यत् अनयोः देशयोः संयोगात्मिका युतिः समकालीनानां संकटानां निरसने महत्त्वपूर्णां भूमिकां निर्वोढुं शक्नोतीति। अपि च अद्य सर्वोच्चन्यायालयेन अलीगढ़ मुस्लिम विश्वविद्यालयाय अल्पसंख्यक विश्वविद्यालयः अस्ति इति विषये 67/9/2010 निर्णयः निरस्तीकृतः। अथ वार्ताः विस्तरेण। महाराष्ट्र झारखण्डयोः सम्भावितयोः विधानसभा निर्वाचनयोः प्रसंगे राजनीतिकदलैः प्रचाराभियानानि तीव्रतया विधीयन्ते। विभिन्नानां राजनीतिकदलानां प्रमुखनेतारः एकस्थानानन्तरं द्वितीयेति रीत्या जनसभाः पथप्रदर्शनादीनि च समाचरन्तः सन्ति, येन मतदातारः तेषां पक्षे भवेयुरिति ते अपेक्षन्ते। प्रधानमन्त्री भाजपेति दलस्य च वरिष्ठनेता श्री नरेन्द्र मोदी धूले इति क्षेत्रे एकां नैर्वाचनिकसभां सम्बोधितवान्। तेनोक्तं यत् भारतस्य विकासाय महिलानां विकासः महत्त्वपूर्णः अस्ति। प्रधानमन्त्रिणा प्रोक्तं यत् तस्य सर्वकारः महिलानां कल्याणाय प्रतिबद्धोऽस्ति। तेनोक्तं यत् महाराष्ट्रे विकासस्य या गतिः विगत सार्धद्वयवर्षेभ्यः प्रवर्धितास्ति तस्याः सातत्यं नितरां भवेदिति। तेनोक्तं यत् तस्य प्रशासनम् आगामिषु 5 वर्षेषु महाराष्ट्रराज्यं विकासस्य नूतनाम् उन्नतिं प्रति नेष्यति। हमारी सरकार महिलाओं के सशक्तिकरण के लिए जो कदम उठा रही है, आप जानते हैं कि महायुति सरकार की ये माझी लाड़की बहन योजना की सिर्फ महाराष्ट्र में नहीं, देश के हर कोने में चर्चा है। तेन सबलं प्रतिपादितं यत् केवलं महायुति प्रशासनमेव राज्याय आवश्यकं सुशासनदाने समर्थमस्तीति। अपराह्ने मोदिना नाशिकक्षेत्रे एका जनसभा सम्बोधिता। महाराष्ट्रस्य शिराला क्षेत्रे गृहमन्त्रिणा अमितशाहेन अद्य एका जनसभा सम्बोधिता। एतन्मध्ये एनसीपी एसपी इति दलस्य प्रमुखेण श्री शरद पवारेण महाविकास अघाड़ीति दलसंयुतेः प्रत्याशिनः पक्षे वर्धायां प्रचाराभियानं प्रचालितम्। तस्यैव दलस्य नेत्री सुप्रिया सुले इत्यनयापि दलस्य प्रत्याशिनः पक्षे पुणे नगरे प्रचाराभियानं कृतम्। ज्ञातव्यमस्ति यत् 88,200 विधानसभाभ्यः मतदानम् अस्यैव मासस्य 20 दिनाङ्के भविता। कांग्रेसदलनेत्रा राहुल गान्धिना अपि झारखण्डस्य सिमडेगा इति क्षेत्रे INDIA इत्याख्यस्य नैकदलयुतेः प्रत्याशिनः पक्षे प्रचाराभियानं प्रचालितम्। अस्मिन् उपक्रमे श्रीमता गान्धिना निगदितं यत् निर्वाचनमिदं तयोः द्वयोः दलसमूहयोर्मध्ये अस्ति, यत्र एकत्र अस्मादृशाः संविधानरक्षकाः सन्ति, तत्रैव अपरत्र च संविधानस्य समापयितारः इति। तो लड़ाई संविधान को बचाने की है। एक तरफ जो संविधान को बचा रहे हैं, दूसरे तरफ जो संविधान को खत्म करने की कोशिश कर रहे हैं। एक तरफ वो लोग जो आपको आदिवासी कहते हैं, आपकी रिस्पेक्ट करते हैं, आपका आदर करते हैं, और दूसरी तरफ वो लोग जो आपको वनवासी कहते हैं और जो भी आपका है वो छीनना चाहते। लड़ाई ये है, युद्ध ये है। प्रचाराभियानं तत्रापि रुचिकरं जायते, यत्र मध्यावधित्वेन विभिन्नेषु प्रान्तेषु 48 विधानसभाभिः सह वायनाड नान्देडयोः लोकसभा निर्वाचनमपि भवितव्यमस्ति।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपति पदासीनया द्रौपदी मुर्मू वर्यया अद्य विश्वासो व्यक्तीकृतः यत् प्रशासनस्य कथमपि भ्रष्टाचारो न शोढव्यः इति नीतिः भ्रष्टाचारं समूलं नाशयिष्यति। तया प्रोक्तं यत् भारतीय समाजे सत्यनिष्ठा अनुशासनं च जीवनस्य आदर्शौ मन्येते। राष्ट्रपतिः नवदिल्ल्यां केन्द्रीय सतर्कता आयोगस्य सतर्कता जागरूकता सप्ताहावसरे एकस्मिन् कार्यक्रमे सम्बोधयन्ती आसीत्। तयोक्तं यत् भ्रष्टाचारः एकः रोगः अस्ति, अयञ्च समूलतया नाशयितव्यः इति। अवसरेऽस्मिन् तया अभियानस्यास्य प्रशंसा कृता। भ्रष्टाचार आर्थिक प्रगति के लिए अवरोध तो है ही, ये समाज में विश्वास को भी कम करता है। इससे लोगों के बीच में बंधुता कम होती है। इसका व्यापक प्रयास देश की एकता और अखंडता पर भी पड़ता है। प्रतिवर्ष 31 अक्टूबर को सरदार पटेल के जन्मदिन पर हम देश की एकता और अखंडता अक्षुण्ण रखने का संकल्प लेते हैं। राष्ट्रपतिना प्रोक्तं यत् विश्वासः सामाजिकजीवनस्य आधारो वर्तते। भ्रष्टाचारश्च न केवलम् आर्थिकप्रगतौ बाधको भवति, परं समाजे विश्वासमपि न्यूनीकरोति। विदेशमन्त्री डॉक्टर जयशंकरः भारत आसियानयोर्मध्ये सहयोगात्मक रणनीतेः महत्त्वं प्रतिपादयन् सबलम् उक्तवान् यत् उभयोः देशयोः जनसांख्यिकी वरिवर्धमानाश्च अपेक्षाः अन्योन्याश्रितौ स्तः। एतौ च अर्थव्यवस्थायाः वाहकावपि भवितुं शक्नुतः। डॉक्टर जयशंकरः अद्य सिंगापुरे आसियान भारत नेटवर्क ऑफ थिंक टैंक इत्याख्यं चक्रमंचीय सम्मेलनं सम्बोधयन् आसीत्। तेनोक्तं यत् अनयोः देशयोः संयोगात्मिका युतिः समकालीनानां संकटानां निरसने महत्वपूर्णां भूमिकां निर्वोढुं शक्नोति। India and ASEAN are major demographies whose emerging demands can not only support each other but become larger productive forces in the international economy. After all, together we account for more than a quarter of the world's population. अद्य सर्वोच्च न्यायालयस्य 7 न्यायाधीशानां पीठेन त्रयाणां मतानां प्रत्युत्तरे 4 मतैः एस अजीज बाशा इत्यमुं विरुध्य भारत सर्वकारस्य प्रकरणे 67,990-तमवर्षस्य निर्णयः निरस्तीकृतः। यो हि अलीगढ़ मुस्लिम विश्वविद्यालयाय अल्पसंख्यक विश्वविद्यालयः अस्ति इति निर्णयस्य आधारः आसीत्। तस्मिन् निर्णये उक्तमासीत् यद् विधिना स्थापिता कापि संस्था अल्पसंख्यक संस्थानत्वेन स्थापनाय अधिकारं दर्शयितुं न शक्नोतीति। सर्वोच्च न्यायालयेन प्रोक्तं यत् कस्याः अपि संस्थायाः अल्पसंख्यक संस्थायाः स्थानं तदर्थं निरस्तं कर्तुं न शक्यते, यतोहि तस्याः स्थापना वैधानिक व्यवस्थया कृता आसीदिति। पीठेन बहुमता स्वीकृतं यत् न्यायालयेन एतत् अन्वेक्षणं कर्तव्यं यत् विश्वविद्यालयस्य स्थापना केन कृतः, किमर्थञ्च कृतमिति। अन्ते क्रीडावार्तासु प्रथमं क्रिकेट क्रीडा। क्रिकेट क्रीडायाः 20-20 वर्गे अद्य सन्ध्यायां भारत दक्षिण अफ्रीकयोर्मध्ये चतुर्णां क्रीडानां श्रृङ्खलायाः प्रथमा क्रीडा डर्बन नगरस्य किंग्समीड इति क्षेत्रे क्रीडिष्यते। भारतीयदलस्य नायकत्वं सूर्यकुमार यादवेन क्रियते। एडम मॉर्क्रम इत्यनेन च दक्षिण अफ्रीका देशस्य क्रिकेट दलस्य नेतृत्वं क्रियते। दलश्रेण्यां यत्र भारतं प्रथमं स्थानं धत्ते तत्रैव दक्षिण अफ्रीका देशः 6ठतमं स्थानं धरति। कोरिया बैडमिंटन मास्टर्स प्रतिस्पर्धायाम् एकलपुरुषवर्गे उपान्त्यचक्रे भारतस्य किरण जॉर्ज इत्यनेन स्वीयस्थानं सुनिश्चितम्। प्रागुपान्त्यचक्रे अद्य प्रातः सः जापानदेशस्य ताकुमा ओबायासी इत्यमुं पराजितवान्। इति वार्ताः।